श्री अय्यप्प अष्टोत्तर ॐ महाशास्त्रे नमः ॐ महादेवाय नमः ॐ महादेवसुताय नमः ॐ अव्ययाय नमः ॐ लोककर्त्रे नमः ॐ लोकभर्त्रे नमः ॐ लोकहर्त्रे नमः ॐ परात्पराय नमः ॐ त्रिलोकरक्षकाय नमः ॐ धन्विने नमः ॐ तपस्विने नमः ॐ भूतनायकाय नमः ॐ मन्त्रवेदिने नमः ॐ महावेदिने नमः ॐ मारुताय नमः ॐ जगदीश्वराय नमः ॐ लोकाध्यक्षाय नमः ॐ अग्रगण्ये नमः ॐ श्रीमते नमः ॐ अप्रमेयपराक्रमाय नमः ॐ सिंहारूढाय नमः ॐ गजारूढाय नमः ॐ हयारूढाय नमः ॐ महेश्वराय नमः ॐ अनर्घाय नमः ॐ नानाविद्यविशारदाय नमः ॐ नानारूपधराय नमः ॐ वीराय नमः ॐ भूतेशाय नमः ॐ भूतिदाय नमः ॐ भृत्याय नमः ॐ इक्षुधन्विने नमः ॐ पुष्पबाणाय नमः ॐ महारूपाय नमः ॐ महाप्रभुवे नमः ॐ मायादेवीसुताय नमः ॐ मान्याय नमः ॐ महानीताय नमः ॐ महागुणाय नमः ॐ महाशैवाय नमः ॐ महारौद्राय नमः ॐ वैष्णवाय नमः ॐ विष्णुपूजकाय नमः ॐ विघ्नेश्वराय नमः ॐ वीरभद्रेशाय नमः ॐ भैरवाय नमः ॐ मेरुशृङ्गसमासीनाय नमः ॐ देवाय नमः ॐ जगन्नाथाय नमः ॐ गणनाथाय नमः ॐ गणेश्वराय नमः ॐ महायोगिने नमः ॐ महामायिने नमः ॐ महाज्ञानिने नमः ॐ स्थिराय नमः ॐ देवशास्त्रे नमः ॐ भूतशास्त्रे नमः ॐ नागाहराय नमः ॐ नागकेशाय नमः ॐ व्योमकेशाय नमः ॐ सनातनाय नमः ॐ सुगुणाय नमः ॐ निर्गुणाय नमः ॐ नित्याय नमः ॐ नित्यसन्तृप्ताय नमः ॐ निराश्रयाय नमः ॐ लोकाशयाय नमः ॐ गणाधीशाय नमः ॐ मल्लकासुरभञ्जनाय नमः ॐ त्रिमूर्तय नमः ॐ दैत्यमथनाय नमः ॐ प्रकृतये नमः ॐ पुरुषोत्तमाय नमः ॐ कालज्ञानिने नमः ॐ महाज्ञानिने नमः ॐ कमदाय नमः ॐ कमलेक्षणाय नमः ॐ कल्पवृक्षाय नमः ॐ महारुक्षाय नमः ॐ विद्यावृक्षाय नमः ॐ विभूतिदाय नमः ॐ रोगहन्त्रे नमः ॐ प्राणदात्रे नमः ॐ परगर्वविभञ्जनाय नमः ॐ सर्वशास्त्रार्थतत्त्वज्ञाय नमः ॐ नीतिमते नमः ॐ पापभञ्जनाय नमः ॐ परमात्मने नमः ॐ सताङ्गताय नमः ॐ अनन्तादित्यशङ्काय नमः ॐ सुब्रह्मण्यानुजाय नमः ॐ बलिने नमः ॐ भक्तानुकम्पिने नमः ॐ देवेशाय नमः ॐ भगवते नमः ॐ भक्तवत्सलाय नमः ॐ नानाशतधराय नमः ॐ नानाप्राणिसेविताय नमः ॐ गङ्गाभरणोत्तमाय नमः ॐ षण्मुखध्रुवाय नमः ॐ मुनिसङ्गसेविताय नमः ॐ भीमहासपराक्रमाय नमः ॐ चतुष्षष्टिकलामयाय नमः ॐ ॐद्विजुर्समर्थाय नमः ಸಂಸಾರತಾಪವಿ ಭ್ರಮ ಓಂ ಪಶುಲೋಕವಿಭಂಕರ ನಮಃ ಓಂ ಪುಷ್ಕಾಪೂರ್ಣ ಸಂಯೂಯ ನಮಃ ಇತಿ ಶ್ರೀ ಅಯ್ಯಪ್ಪ ಸರ್ವೇ ಜನ ಸುಖಿನೋ ಭವಂತು